बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्री हनुमान जी सरकार की जय। श्रीमद् भागवत सप्तम स्कंधे अथ चतुर्थो अध्यायः। श्री नारद उवाच। एवं व्रतः सतधृतिर्हिरण्यकशिपोरथ प्रादात् तपसा प्रीतो वरांस्तस्य सुदुर्लभान्। श्री ब्रह्मोवाच। ताते मे दुर्लभाः पुंसां यान् वृणीषे वरान् मम तथापि वितराम्यङ्ग वरान् यदपि दुर्लभान्। ततो जगाम भगवानं मोघानुग्रहो विभुः पूजितो शूरवर्येण स्तूयमानः प्रजेश्वरैः। एवं लब्धवरो दैत्यो बिभ्रदेममयं वपुः भगवत्यकरोद्द्वेषं भ्रातुर्वर्धनमनुस्मरन्। सविजित्य दिशः सर्वा लोकाश्च त्रीन् महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुणोरगान् सिद्धचारणवेद्याध्रान् नृसीन् पितृपतीन् मनून् यक्षरक्षः पिशाचेनान् यक्षरक्षः पिशाचेशान् प्रेतभूतपतिनथ सर्वसत्त्वपतिं जित्वा वशमानीय विश्वजित् जहार लोकपालानां स्थानानि सहितेजसा। देवोद्यानश्रियाजुष्टं मध्यास्ते स्मृतिविष्टपं महेन्द्रभवनं साक्षात् न निर्मितं विश्वकर्मणा। महेन्द्रभवनं साक्षात् न निर्मितं निर्मितं विश्वकर्मणा। त्रैलोक्यलक्ष्म्यायतनं मध्युवासाखिलर्धितमत् यत्र विद्रुमसोपाना महामार्कता भुवः यत्र स्फाटिककुडयानि वैदूर्यस्तम्भपङ्क्तयः यत्र चित्रवितानानि पद्मरागासनानि च पयः फेननिभाः शय्या मुक्तादाम परिच्छदाः कूजद्भिर्नूपुरैर्देव्यः शब्दयन्ते तस्ततः रत्नस्थलीषु पश्यन्ति सुदतिः सुन्दरं मुखं। तस्मिन् महेन्द्रभवने महाबलो महामनान् निर्जितलोक एकराट् रेमेभिवन्द्याङ्घ्रियुगः शूरादिभिः प्रतापितैरोर्जितचण्डशासन् तमङ्गमत्तं मधुनूरिगन्धिना बिभ्रत् ताम्राक्षं शेषधिष्णयपाः उपासतोपायन् पाणिभिर्विना त्रिभिस्तपो योगबलौजसां पदं जगुर्महेन्द्रासन्मोजसा स्थितं विश्वावसुस्तुम्बुरुरश्मदादयः गन्धर्वसिद्धा ऋषयोस्तु वन्मुहुर्विद्याधरा अप्सरसश्च पाण्डव स एव वर्णाश्रमिभिः क्रतुभिर्भूरि दक्षिणैः एज्यमानो हविर्भागान् गृहीत स्वेन तेजसा। अकृष्टपच्या तस्यासीत् सप्तद्वीपवती मही तथा कामदुघाध्योस्तु नानाश्चर्यपदं नभः रत्नाकराश्च रत्नौघास्तत्पत्न्यशोचुहुरु उर्मिभिः क्षारशीदुघ्रतक्षौद्र दधिक्षीरामृतोदकाः शैलाद्रोणिभिराक्रीडं सर्वऋतुषु
गुणान् द्रुमाः दधार लोकपालानाम् एक एव पृथक् गुणान् स इत्थं निर्जितककुबे कराट् विषयान् प्रियान् यथोपजोषं भुञ्जानो नातृप्यदजितेन्द्रियः एवमैश्वर्यमत्तस्य द्रप्तस्योच्छात्रवर्तिनः कालो महान् व्यतीयाय ब्रह्मशापमुपेयुषः संविघ्नाः सर्वे लोकाः सपालकाः अन्यत्रालब्धशरणाः शरणं यो रक्षितुं तस्यै नमोऽस्तु काष्ठायै यत्रात्मा हरिरीश्वरः यद् गत्वा न निवर्तन्ते शान्ता सन्न्यासिनो मलाः इति ते संयतात्मानः समाहितधियो मलाः उपस्थस्थुर्हृषीकेशं विनिद्रावायुभोजनाः तेषामाविर्भूद्वाणी अरूपा मेघनिःश्वना सन्नादयन्ति ककुभः साधूनां भयङ्करी मा भैष्टविबुधश्रेष्ठाः सर्वेषां भद्रमस्तु वः मद्दर्शनं हि भूतानां सर्वश्रेयोपपत्तये ज्ञातमेतस्य दौरात्म्यं दैतेयापसदस्य च तस्य शान्तिं करिष्यामि कालं तावत् प्रतीक्षत यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः स वा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुताय महात्मने प्रहरादाय यदा दुह्योधनस्येऽपि वरोर्जितम् श्री नारद उवाच इति युक्ता लोकगुरुणा तं प्रणम्य दिवौकसः न्यवर्तन्त गतोद्वेगा मेनिरे चाशुरं हतं तस्य दैत्यपतेः पुत्राश्चत्वारः परमाद्भुताः प्रहरादो भून्महस्तेषां गुणैर्महदुपासकाः ब्रह्मण्यः शीलसम्पन्नः सत्यसन्धो जितेन्द्रियः आत्मवत् सर्वभूतानाम् एकः प्रियसुहृत्तमः दासवत् सन्नतार्याङ्घ्रिः पितृवद्दीनवत्सलः भ्रातृवत् सदृशे स्निग्धो गुरुश्रीश्वरभावनः विद्यार्थरूपजन्माढ्यो मानस्तम्भविवर्जितः नोद्विग्नचित्तो व्यसनेषु निःस्पृहः श्रुतेषु दृष्टेषु गुणेषु वस्तुदृक् दान्तेन्द्रियप्राणशरीरधीः सदा प्रशान्तकामो रहितासुरः यस्मिन् महद्गुणा राजन् गृह्यन्ते कविभिर्मुहुः न ते धुनापि धीयन्ते यथा भगवतीश्वरे यं साधुगाथा सदसि रिपवोऽपि सुरा नृप प्रतिमानं प्रकुर्वन्ति किमुतान्ये भवादृशाः गुणैरलं सङ्ख्यैर्माहात्म्यं तस्य सूच्यते वासुदेवे भगवती यस्य नैसर्गिकी रतिः न्यस्तक्रीडनको बालो जडवत्तन्मनस्तया कृष्णग्रहगृहीतात्मा न वेद जगदीदृशम् आसीनः पर्यटन्नसनन् शनः पप्रपिबन् ब्रुवन् नानुसन्धत्त एतानि गोविन्दपरिरम्भितः क्वचिद्रुदति वैकुण्ठ चिन्ताशबलचेतनः क्वचिद्धशति तच्चिन्ता ह्राद उद्गायति क्वचित् नदति क्वचिद् उत्कण्ठो विलज्जो नृत्यति क्वचित् भावनायुक्तस्
तन्मयोऽनुचकारः क्वचिद् उत्पुलकस्तूष्णीम् आस्ते निर्वृतः अस्पन्दप्रणयानन्द सलिलामीलिते क्षणः स उत्तम श्लोकपदारविन्दयोर्निसेवया किञ्चन सङ्गलब्ध्या तन्वन् परां निर्वृतिमात्मनो मुहुर्दुःसङ्गदीनान्यमनः समं व्याधात् तस्मिन् महाभागवते महाभागे महात्मने हिरण्यकशिपुराजन् करोदघमात्मजे। श्री युधिष्ठिर उवाच देवर्ष एतदिच्छामो वेदितुं तौ सुव्रत यदात्मजाय शुद्धाय पिता दात साधवे ह्यघं पुत्रान् विप्रतिकूलान् स्वान् पितरः पुत्रवत्सलाः उपालभन्ते शिक्षार्थं नैवाघं परो यथा किमुतानुवशान् साधुस्तादृशान् गुरुदेवतान् एतत् कौतूहलं ब्रह्मन् न अस्माकं विधं प्रभो पितुः पुत्राय यद्द्वेषो मरणाय प्रयोजितः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तम स्कन्धे प्रहलादचरिते चतुर्थोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।